सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै नारायणाद्ब्रह्मा जायते नारायणाद्रुद्रो जायते नारायणादिन्द्रो जायते नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगुं सर्वं यद्भूतं यच्च भव्यं पदमध्ये गोविन्द अनपब्रुवः सर्वमायुरेदे विन्दते प्राजापत्यं रायस्पोजं गोपत्यं ततो मृदत्तमश्नुते ततो मृदत्तमश्नुतयते य एवं वेद एतद् सामवेदशिरो योधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकारयते ताने कथा समभरद्ददे तदोमिदे यमुक्त्वा वक्ष्यते योगी जन्म संसारबन्धनात् ॐ नमो नारायणायेति मन्त्रो भासकः वैकुण्ठभुवनलोकं गमिष्यते तदिदं परं पुण्डरीकं विज्ञानघनम् तस्मात्तरिरावमात्रन् मोदे एवं वेद इत्युपनिषत् सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः जागुंसयो अस्कभाय तद्धरगो सभस्तं विचक्रमाणस्त्रेभोरुगायो कृष्णो रदाटमसि कृष्णो पृष्ठमसि कृष्णा स्न्यप्त्रे स्थो विष्णो स्योरसि कृष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपादो अस्य नरो यत्र देवयवो वदन्ते रुद्रमस्य सहि बन्धुरित्थाः विष्णो पदे परमे मध्वोत्सः पृथग्विष्णुस्तवते वीर्याय मृगोणभीमः कुजरो गिरिष्ठाः यस्योरुचिद्रुच विक्रमणेषु अभिक्ष्यन्ति भुवनानि विश्वा परमात्रया धनुवावृधान न देवहिर्दमन्नश्रवन्ते उभे ते विघ्नरजसे पृथिव्यान्द्राय विष्णुर्मनुषेदसस्यन् ध्रुवासो अस्य गीरयोजनातः पुरुक्षितयो धृतनिवादकार तिर्देवः पृथिवे मेषयेता विचक्रमे सतश्च सन्नहित्वा
प्रविष्णुरस्तु नवदस्तमेयान् श्वेतकुत्यस्य स्थविरस्य नाम अतो देवा वन्दनायतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि तदेवतम् समूढमस्य वागुं सुरे तद्विप्रादो विमन्यबोधाग्रवात् सस्वमिन्धते विष्णार्यद्वारवं पदम् विश्वदः परमान् नित्यं विश्वन्नारायणगुम्भरम् विश्वमेवेदं पुरुषस्तद्विश्वमुपदेवते पदं विश्वस्यात्मेश्वरगुप्ताश्वतगो शिवमच्युतो नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मदत्तं नारायणः परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते विवा नरगोधिराभिर्गुणं भक्त्या घोरसन्निहं तस्यान्ते दुर्गोऽस्मिन् परमं प्रतिष्ठितं तस्य मध्ये महानन्दविस्तारविश्वदाभ्यः सोऽग्रमग्रविरङ्गधर्महारमकरङ्गवे गोविन्द गोविन्द वेंकटेशाय मंगलम श्रीवैकुंठविरक्ताय स्वामी पुष्करणीतले रमया नमनाय वेंकटेशाय मंगलम गोविंद